व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य पादस्य पदाज्यातिगोपहतेषु पद्यत्यदर्थे वा घोषमिश्रशब्देषु उदकस्योदः संज्ञायाम् एकहलादौ पूरितव्येऽन्यतरस्याम् एतेषां सूत्राणां विचारः क्रियमाणः वर्तते। तत्र तावत् हृदयस्य हृल्लेख यदनलासेषु इति सूत्रविषये पूर्वं कैयटदृष्ट्या विचार्यते, क्षम्यतां काशिकादृष्ट्या विचार्यते। एतस्य सूत्रस्य अर्थं वदति काशिकाकारः। हृदयस्य हृत् इति अयम् आदेशः भवति एवं लेख यत् अण लास इत्येतेषु परतः, अर्थात् हृदयस्य हृत् इति आदेशः तदैव भवति यदा उत्तरपद्यत्वेन लेख इति शब्दः यत् अण इति प्रत्ययौ लास इति शब्दः परत्वेन स्युः। यथा हृदयं लिखति इति हृल्लेखः, अत्र लेख शब्दे परे अत्र हृदय इत्यस्य स्थाने हृत् इति आदेशे सति हृल्लेखः इति भवति। एवं हृदयस्य प्रियमिति विग्रहे यत् प्रत्यये कृते सति हृद्यम् इत्यत्र हृदयस्य अत्र हृद् इति आदेशः भवति। एवं हृदयस्य इदं हार्दम् इति अणप्रत्ययविषयेऽपि अत्र हृदयस्य स्थाने हृत् इति आदेशः। एवं लास इति उत्तरपदे परेऽपि हृदयस्य लासः हृल्लास इत्यत्रापि हृदयस्य हृद्भावः भवति। अत्र लेख इति शब्दोऽपि यद्यपि अणन्तः अणप्रत्ययान्तः वर्तते। हृदयं लिखति इति हृल्लेखः, अत्र उपपद्मतिङ् इति सूत्रेण अत्र समासः भवति। एवं कर्मण्यणि सूत्रेण अत्र अणप्रत्ययः वर्तते। तो लेख इति अणन्तस्यैव ग्रहणम् अत्र कर्तुं शक्यते। लेख इति शब्दः घय प्रत्ययान्त्योऽपि भवति, तस्य ग्रहणं न करणीयम् इति तात्पर्यं वर्तते। घय प्रत्यये कृते सति तु हृदयस्य लेखः हृदयलेखः इत्येव तत्र शब्दः सिद्ध्यति इति ज्ञातव्यं वर्तते। एतदेव लेखग्रहणं ज्ञापकम् उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्ताग्रहणस्य अत्र प्रतिपादितं वर्तते। अन्यथा अणि प्रत्ययस्य उल्लेखः वर्तते एव, अणप्रत्यान्तत्वेनापि तस्य ग्रहणं भवितुमर्हेत्। किमर्थं पुनः अत्र लेखग्रहणं? तल्लेखग्रहणम् अत्र व्यर्थीभूय कल्पयति। उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं नास्ति, तेन अत्र तदन्तग्रहणं न भवति। फलतः लेख शब्दस्य अत्र कथनम् आवश्यकं भवति इति बोध्यम्। तो एवं एतत्सूत्रविषये काशिकाकारः व्याख्याति। अधुना वयं भाष्यदृष्ट्या विचारयामः। भाष्यकारः अत्र अणप्रत्ययग्रहण विषये किञ्चित् चिन्तयति। कथयति यत् अणग्रहणम् इदं प्रत्ययग्रहणं तत्र प्रत्ययग्रहणे यस्मात् सविहितः सदादिः तदन्तस्य ग्रहणम् इति परिभाषा वर्तते। तेन यः अणप्रत्ययान्तः तस्यापि ग्रहणे अत्र भवितुमर्हेत्, अनन्ते प्राप्नोति।
तत्र प्रश्नः भवति यद् अणग्रहणे रूपग्रहणं लेखग्रहणात् इति वार्तिकं वर्तते। अत्र किञ्चित् विचारणीयं वर्तते। अत्र यद् भाष्यकारः व्याख्यातवान् यत् अणग्रहणमिदं प्रत्ययग्रहणं तत्र प्रत्ययग्रहणे यस्मात्सभितस्तदादेर् ग्रहणं भवति यत् अनन्ते प्राप्नोति अनन्ते प्रति शब्दे परे अत्र हृदयसः हृत् इति आदेशः प्राप्नोति इति विचारयति। अत्र नागेशः किञ्चित् स्वयमेव विचारयति। सः विचारः तस्य द्रष्टव्यः ज्ञातव्यश्च। तत्र कथयति ननु प्रत्ययग्रहणे अपञ्चम्याः इति निषेधात् तत्र तदन्तविधिः न भवितुमर्हति यत् पञ्चम्यन्तात् परः वर्तते। तर्हि कथम् अत्र एतस्य प्रवृत्तितन्दग्रहणस्य क्रियते? यदणोः परतः इत्युक्ते कस्मात् इति आकांक्षा यद्यपि पञ्चमी साक्षात् नास्ति इति कश्चन वक्तुं शक्नोति, किन्तु अत्र यदणोः परतः इत्युक्ते कस्मात् इति आकांक्षा सत्त्वात् अर्थात् हृदयात् यत् अणप्रत्ययः परतः अतः अत्र पञ्चम्याः ग्रहणं भवति। फलतः प्रत्ययग्रहणे च पञ्चम्याः इति निर्देशस्य तत्र तदन्तविधिः न भवितुमर्हति इति कथनं वर्तते। परतः तस्य आदेश इत्यपगमात् अतएव च सुपि च इत्यादौ अपि तदन्तविधिर्न भवति इति प्रश्नः भवति। एतस्य समाधानम् अत्र वदति नागेशः। कथयति उत्तरपदे इत्यनेन अन्वयाय तमेव विशेषम् आश्रित्य सामर्थ्येन तदन्तविधि इत्यदोषात्। अतो हि अत्र उत्तरपदे इत्यस्य अधिकारः। तो उत्तरपदे इत्यस्य अधिकारस्य सत्त्वात् उत्तरपदे इत्यनेन अन्वयाय अत्र अणग्रहणं वर्तते। उत्तरपदे अणि परे एवं रूपेण अतः पञ्चम्यन्तात् परत्वं तत्र नास्ति। तो अपञ्चम्याः इति प्रत्ययग्रहणे च पञ्चम्यः इति निषेधः अत्र प्रवर्तते। तेन अन्वयाय तमेव विशिष्यम् आश्रित्य समर्थ्येन अत्र तदन्तविधिः भवितुमर्हति तथा न दोषः इति मत्वा अत्र भाष्यकारस्य विचारः प्रवृत्तः वर्तते। सिद्धान्ते तु एतद्विषये उत्तरपदे इति असम्बन्धः ज्ञापकादेव बोध्यम्। सिद्धान्त इत्यस्य किं तात्पर्यम् इति विषये यतो हि अत्र विचारः अतएव प्रवर्तते यतो हि भाष्यविषये यथा चिन्तयति कैयटः यथा च नागेशः तथैव अत्र सम्पादकः यः वर्तते सोऽपि स्वीयं हृद्यं यत्र कुत्रापि विचारयत्येव। अत्र एतस्य टिप्पणीकारकः यः आचार्यः वर्तते यः एतस्य भाष्यग्रन्थस्य सः अत्र भार्गवशास्त्री। अत्र भार्गवशास्त्री अत्र मध्ये मध्ये टिप्पणीमपि विदधाति। अत्र यत् कथनं नागेशस्य वर्तते सिद्धान्ते तु एतस्य विषये उत्तरपदे इति असम्बन्धः ज्ञापकादेव बोध्यम् इति। अत्र सिद्धान्ते तु इत्यनेन कः सिद्धान्तः इत्यस्य ज्ञानं नैव भवति। कुत्रापि कैयट ग्रन्थस्तु अत्र अस्त्येव नहि। नागेशः केवलं सिद्धान्ते तु इत्येव लिखितवान्। अतः अत्र भार्गवः स्वकीय टिप्पण्यां कथयति सिद्धान्ते तु गिले गिलस्य इत्यर्थतदन्तविधिना गिलान्ते उत्तरपदे इत्यर्थे तेमिंग गिल गिल इत्यस्यैव अनेनैव सिद्धेः गिले गिले इत्यच इत्यस्य वैयर्थेन उत्तरपदाधिकारे प्रातिपदिकग्रहणेन तदन्तग्रहणम् इत्यपि ज्ञाप्यते। तेन उत्तरपदम् इति विशेष्यं न इति भाव इति सिद्धान्ततया एतस्य कथनं वर्तते। अर्थात् अत्र एतस्य विषये अत्र ज्ञातव्यम् एवं वर्तते यत् अत्र गिले गिलस्य इति यत् कथनं वर्तते तद्विषये अत्र
इयं परिभाषा अत्र कृता वर्तते उत्तरपदाधिकारे प्रातिग्रहणेन तदन्तग्रहणम् इत्यपि ज्ञाप्यते। तेन उत्तरपदम् इत्यस्य इति विशेष्यम् अत्र न भवति इति मत्वा अत्र एवंभूतः विचारः प्रवर्तितः। अग्रे तावत् भाष्यकारः वार्तिककारश्च एतावुभवपि पूर्वस्याः जिज्ञासायाः अत्र समाधानं कर्तुम् अत्र कथयतः यत् अणग्रहणे रूपग्रहणं लेखग्रहणात् यत् अणग्रहणे रूपग्रहणं द्रष्टव्यं तादृशम् अणप्रत्ययस्य ग्रहणं नास्ति। अण इति स्वरूपस्य ग्रहणमपि बोध्यं। कुतः? लेखग्रहणात्, अन्यथा लेखग्रहणं व्यर्थं स्यात्। तो लेखग्रहणात् अत्र ज्ञाप्यते अण इति रूपग्रहणं करणीयम्, अर्थात् अण इत्येव शब्दस्वरूपं तत्र परे भवेत् इति तात्पर्यं वर्तते। रूपस्य ग्रहणं न तु तदन्तस्य इत्यर्थः। रूपस्य ग्रहण रूपग्रहणम् इत्यस्य तात्पर्यं रूपस्य ग्रहणं न तु तदन्त तत्प्रत्ययान्तस्य ग्रहणं। यदणग्रहणे रूपग्रहणं लेखग्रहणात् लेखग्रहण ज्ञापकात् इति उच्यते। ज्ञाप्यते चार्यः न यत् अणन्ते भवति इति। अत्र अणन्ते शब्दे परे अत्र हृदयस्य हृदय इति आदेशः न भवति। एतद्वचनान्यथा अनुपपत्या लेख शब्दः अणन्तः गृह्यते न तु घयन्तः। घञ् प्रत्यये हृदय लेख इत्येव भवति इति कैयटः अपि प्रतिपाद्य तस्यैव अनुकरणं काशिकाकारोऽपि कृतवान् इति एकं ज्ञापकं वर्तते, एकं समाधानम्। अपरं च समाधानम् अत्र कथ्यते। अपर आह कश्चन अन्यः एतद् विषये किञ्चित् प्रतिपादयति। अत्यल्पं विदं ज्ञाप्यते, अर्थात् भवतः यद् ज्ञापनं वर्तते तद् अत्यल्पम्। अत्यल्पम् इत्युक्ते तत्र संकुचितं वर्तते। ज्ञापनं व्यापकं भवेत् नाम। अतः ते भाष्यकारः कथयति अत्यल्पम् इदं ज्ञाप्यते। सर्वत्रैव उत्तरपदाधिकारे प्रत्ययग्रहणे रूपग्रहणं द्रष्टव्यम् एवं करणीयमस्ति। उत्तरपदाधिकारे प्रत्ययग्रहणे तदन्तग्रहणं न भवति इति धिया रूपग्रहणं द्रष्टव्यम् इति उच्यते। तेन तदन्तग्रहणं भवति इत्यस्य किं तात्पर्यं? प्रत्ययस्वरूपस्य ग्रहणं भवति, न तु प्रत्ययान्तस्य ग्रहणं भवति इति अनेन सिद्ध्यते। प्रश्नः भवति, भवान् एतत् परिभाषास्वरूपं ज्ञापयति, प्रमाणं किं ज्ञापने? किञ्च ज्ञापकं वर्तते। तदा उच्यते कुतः? लेखग्रहणादेव। लेखग्रहणादेव ज्ञाप्यते तत्। किं प्रयोजनं? कुमारी गौरतरा। अत्र आदिषु नद्याः ह्रस्वो भवति, ह्रस्वत्वं प्रसिद्धि। कुमारी गौरीतरा इत्यत्र कुमारीतरा इति भवति। अत्र कुमारीतरा इत्यत्र ह्रस्वः भवति। तत्र अत्रापि ह्रस्वः स्यात्। कुमारी गौरीतरा इत्यत्र। कुमारी चासो गौरीतरा इति कुमारी गौरीतरा इत्यत्रापि कुमारी इत्यत्र तरप्रत्यान्ते गौरीतरा इति शब्दे परे अत्रापि ह्रस्वस्य प्रसंगः स्यात्। स च ह्रस्वः न भवेत् इति कृत्वा अत्र तथा ग्रहणं करणीयम्। उत्तरपदाधिकारे प्रत्ययग्रहणे रूपग्रहणे वे करणीयम्। कुमारी गौरतरा घादिषु यथा ह्रस्वो न भवति, यथा घारु अत्र ह्रस्वः न भवति तथा अत्रापि न भवति। अत्र एतद्विषये किञ्चित् प्रतिपादयति कैयटः। सः कथयति प्रकरणापेक्षं ज्ञापकम् आश्रियते न तु एतत् योगापेक्षम्। एतद् ज्ञापकं योगापेक्षं नास्ति, अपि तु प्रकरणापेक्षं वर्तते। कुमारी गौरतरा एतत् उदाहरणम् अत्र वर्तते। अत्र समासस्तु उदाहार्यः अत्र कुमार गौरीतरा इति भवति। अत्र हि घान्ते उत्तरपदे पुंवद्भावं बाधित्वा ह्रस्वत्वं स्यात्। संज्ञाविधौ च प्रत्ययग्रहणे तदन्तविधेः प्रतिषेधः। उत्तरपदाधिकारे तु उत्तरपदस्य अत्र घेन इत्युक्ते
घ संज्ञकेन घ तरप तपो घ इति सूत्रेण घ संज्ञा तरप तमपोः भवति इति घेन विशेषणात् स्यादेव तदन्त विधि किन्तु संज्ञा विधौ तदन्त विधि निषेधस्य तु इत्यत्र धातुकारस्य नत्व निवारणम् अत्र नत्वं न भवति नैव दृशत्तीर्ण इत्यत्र तीर्ण इति तकारस्यापि नत्वं स्यात् इति मत्वा अत्र विचारः प्रवर्तते विशेष्य निर्देश विशेष्यस्य अनिर्देशात् नत्वे निष्ठया तदन्त विद्याभावात् तक्तवतु तकारस्यैव नत्वं प्रवर्तते तीर्णः इत्यत्र तीर्णवान् इत्यत्र धातु तकारस्य नत्वं न प्रवर्तते अन्यथा अत्र दृशत्तीर्णः इत्यत्र यथा त प्रत्ययः गृह्यते तथैव क्तान्तस्यापि ग्रहणं स्यात् तेन रदाभ्यां निष्ठातुरः पूर्वस्य च दः इति सूत्रेण दृशति नकारात् परस्य तीर्ण इति तकारस्यापि नत्वं स्यात् तन्न भवेत् इति कृत्वा तथा समाधानमत्र कृतं वर्तते। अत्र पुनः किमपि कथनं वर्तते भाष्यकारस्य यद्यपेतत् ज्ञाप्यते भवतु नाम भवतः ज्ञापनमस्तु नाम किन्तु खित्यनभ्यस्य इति खित्येव अनन्तरस्य अनभ्यस्य ह्रस्वत्वं प्राप्नोति अन्यस्य ह्रस्वत्वं न स्यात् उच्यते खित्यन्तरः ह्रस्वभावी नास्ति इति कृत्वा खिदन्तेर उत्तरपदे भविष्यति खिति अनन्तरः ह्रस्वभावी नास्ति अर्थात् खिति परे खित्यव्यवहित कश्चन ह्रस्व विधानं नास्ति इत्यर्थः इति कृत्वा खिदन्ते उत्तरपदे ह्रस्व विधानं भवति इति अनेन सिद्ध्यति ननु चायमस्ति स्तनन्धयः अत्र भवितुमर्हेत् तदा उच्यते अत्रापि नास्ति कथमिति अत्रापि शपा व्यवधानं वर्तते शप् प्रत्ययस्य अत्र व्यवधानम् अस्ति स्तनन्धः इत्यत्रापि यतोहि यदा खश् प्रत्ययः भवति खश् प्रत्ययस्य शित्वात् अत्र कर्तर् इति न शप् प्रत्ययः अतः शप् प्रत्ययस्य अत्र व्यवधानं भवति इति मत्वा अत्र विचारः अयं प्रवर्तितः यद्यपि उच्यते स्तनन्धै इत्यत्र खश् प्रत्ययः भवति अत्र शप् प्रत्ययः भवति अत्र धय अ इत्यवस्था जायते खश् प्रत्ययस्य अ इति शप् प्रत्ययस्य अ इति अनयोः अत्र अतो गुणेति पररूपे सति अ एव अवशिष्यते तेन एकादेशे कृते तस्यैव अकारस्य तत्र सत्वात् एकस्यैव अत्र व्यवधानं नास्ति व्यवधानाभावात् अत्र ह्रस्वादि विधानं करणीयमस्ति तदा उच्यते एकादशे कृते नास्ति व्यवधानं तदा उच्यते एकादेशः पूर्वविधौ स्थानिवद् भवति एकादेशः पूर्वविधौ स्थानिवद् भवति अचः परस्मिन् पूर्वविधौ इति सूत्रेण अत्र पूर्वविधौ स्थानिवद् भवति अतः स्थानिवत्वाद् व्यवधानं तस्य भवत्येव अतः शपा व्यवधानं स्थानिवत्वात् स्यात् एकादेशे कृते अथवा एतद् ज्ञापयति आचार्यः खिति अनन्तरस्य न भवति यद् अयम् अनभ्यसे इति प्रतिषेधं शास्ति खित्यनभ्यस्य इति सूत्रस्य अत्र प्राप्यते अत्र खित्यनन्तरस्य न भवति कथं यत् अनभ्यसे इति प्रतिषेधं स्यात् न हि खिति अनन्तरम् अव्ययम् अस्ति खिति अनन्तरं किमपि अव्ययं नास्ति इत्येवं रूपेण अत्र समाधानमपि कृतं तो इत्थम् एतत् सूत्रस्य विषये व्याख्यानं जायते अतीव शोभनतया एतत् सूत्रस्य व्याख्यानं भगवता भाष्यकारेण भाष्यग्रन्थे व्याख्यातृभ्यां कैयटनागेशाभ्यामपि एतस्य सम्यक्तया व्याख्यानं विहितम् अधुना वयम् अत्र तत्र यद् अन्यत् सूत्रं वर्तते पादस्य पदाज्जातिकोपहतेषु एतद्विषये विचारयामः एतत् सूत्रस्यापि व्याख्यानम् अतीव शोभनतया काशिकाकारः तत्र व्याख्यानम् एतस्य करोति पूर्वम् अर्थं वदति सः पादस्य पद इति अयम् आदेशः भवति आजि आति ग उपहत इत्येतेषु उत्तरपदेषु परे
तेन पादाभ्याम अजति इति पदाजी पादाभ्याम अतति इति पदाजी पदाति अति इति आति इति शब्दे परे अत्र आजिहि आतिहि इति किं स्वरूपं वर्तते? अजति इति आजिहि अतति इति आतिहि अत्र किं कः प्रत्ययः? कर्मणि भवति कर्मणि उपपदे अज धातोः एवं अत्र पादभ्याम अतति अत्र करणे उपपदे अत्र कर्मणि करणे उपपदे पादभ्याम अजति इत्यत्रापि पादभ्याम अतति इत्यत्रापि अत्र अज धातोः पद धातोश्च अत धातोश्च अज्यतिभ्याम पादे च इति औणादिकेन सूत्रेण अत्र इण् प्रत्ययः तत्र एवमपि भवति। अत्र अज धातोः यद्यपि अजेर्वि इति सूत्रेण वि इति भावः भवति किन्तु अत्र विभावोऽपि निपातात् न भवति। अतएव अत्र काशिकाकारः कथयति अत्र अजेः विभावो न भवति अतएव निपातनात्। अतएव निपात इत्युक्ते आति इति कथनं यत् सूत्रे वर्तते आजि इति कथनं सूत्रे वर्तते तदेव निपातनम् एतस्य। पादाभ्यां गच्छति पदगः अत्र गमेर्डः इति डौ प्रत्ययः पादेन उपहतः इति पदोपहतः अत्र तृतीया समासः पादशब्दः वृषादित्वात् आद्युदात्तः तस्य स्थाने यः पदादेशः भवति सोऽपि पदादेशः उपदेशे एव अन्तोदात्तः निपात्यते। तेन पदोपहतः इत्यस्य तृतीया कर्मणि इति पूर्वपदि स्वरत्वेन अन्तोदात्तत्वं भवति पदोपहतः इत्यत्र। पदादिः पदातिः पदगः इत्येतेषु कृत्स्वरेण समासस्य अन्तोदात्तत्वं भवति इति एवं रूपेण स्वरव्यवस्थापि अत्र अनेन काशिकाकारेण प्रतिपादिता। अधुना वयं भाष्यदृष्ट्या एतत्सूत्रं विचारयामः। पदादेशेन्तोदात्तनिपातनं पदोपहतार्थम् यः स्वरविचारः भवद्भिः काशिका कृता श्रुतः स विचारः वस्तुतः भाष्यकार्यः एव। अतएव पूर्वम् एतद्विषये अत्र वार्तिककारः वार्तिकं प्रस्तौति पदादेशे अन्तोदात्त निपातनम् पदादेशे सति अन्तोदात्तस्य निपातनं भवति पदशब्दः अन्तोदात्तः भवति। किमर्थं? पदोपहतार्थं पदोपहतार्थम् इति उदाहरणं तत्र उदाहरणम् अत्र सम्पादनाय अत्र पदादेशे अन्तोदात्त निपातनं कर्तव्यं। किं प्रयोजनं? पदोपहतार्थं पदेन उपहतं पदोपहतं तृतीया कर्मणि इति पूर्वपदे सुरत्ते प्राप्ते अत्र पूर्वपदान्तोदात्तत्वं भवति इति एवं रूपेण उच्यते। यतो हि पादशब्दः मृषादिगणे पठितः फलतः स्वाङ्गसिटा मदन्तानाम् इति सूत्रेण तत्र विकल्पेन आद्युदात्तोऽपि भवति। तदादेश तत्र आदेशे सति आन्तर्यात् आद्युदात्तः प्राप्नोति किन्तु अत्र अनेन अन्तोदात्ते सति अत्र पूर्वपदम् अन्तोदात्तं पूर्वप्रकृतिस्वरेण भवति इति उच्यते। अत्र यतो हि सूत्रेण अत्र पदशब्दः अन्तोदात्तः भवति सूत्रेण भवति पक्षे च स्वरितः भवति स्वरिते वानुदात्ते पदादौ इति सूत्रेण स्वरितः जायते। तो एवं अत्र स्वरत्रयं तृतीयाकर्मणि सूत्रेण पूर्वपदोऽन्त प्रकृतिस्वरः एकादेशे सति तत्र एकादेशे स्वरितो वानुदात्ते पदादौ इति पक्षे स्वरितः पक्षे तु उदात्तः इति एवं व्यवस्था वर्तते। उपदेशिवद् वचनं च स्वरसिद्ध्यर्थम् इति वार्तिकम्। किं कथयति यत्र वार्तिककारः?
किं तात्पर्यम् एतस्य वार्तिकस्य? अत्र उपदेशिवद्भावश्च वक्तव्यः। उपदेशे यादृशं स्वरूपं तादृशमेव स्वरूपम् अत्र प्रयोगेऽपि स्यात् इति उपदेशभावस्य तात्पर्यम्। उपदेशभावस्य वक्तव्यः। किं प्रयोजनं? स्वरसिद्ध्यर्थं वक्तव्यम्। उपदेशावस्थायाम् अन्तोदात्त निपातने कृते समासस्वरेण बाधनं यथा स्यात् पदादिः पदातिः इत्यत्र। अर्थात् उपदेशिनः स्वरः सतिशिष्टेन स्वरेण बाध्यते तथा अस्यापि अत्र बाधितः स्यात् इति एवं रूपेण उपदेशोद्वचनं करणीयम् इत्यर्थः। अत्र यतोहि अत्र कृतस्वर समासं मत्वा अत्र कृतस्वरेण तत्र सिद्धिति भवति। कृतस्वरेण समासान्तो दातत्वस्य अवादत्वात् अत्र कृदुत्तर पूर्वपद प्रकृते स्वरः भवति। अत्र एवं तात्पर्यम् एतस्य भवति। तो एवं स्वर विषये एव केवलं चिन्तनम् एतस्मिन् सूत्रे आसीत् भाष्यकारदृष्ट्या। अग्रे तावत् सूत्रं वर्तते पद्यत्य तदर्थे इति सूत्रम्। किं तात्पर्यम् एतस्य सूत्रस्य? अत्र कथयति काशिकाकारः यत् प्रत्यये परतः पादस्य पद इत्ययम् आदेशः भवति अतदर्थे, तदर्थे न भवति, अतदर्थे भवति। यत् प्रत्यये परे अत्र पादस्य पद इति आदेशः भवति। पादौ विध्यन्ति पद्याः शर्कराः। अत्र पाद शब्दात् यत् प्रत्ययः भवति। अथ च यत् प्रत्यये सति अत्र अनेन सूत्रेण किं भवति? पदादेशः भवति पादस्य स्थाने, पद्याः शर्कराः। अत्र तदर्थः शब्दः तदर्थत्वं नास्ति, अतदर्थत्वं वर्तते। अतः अत्र पद्याः शर्कराः, पद्याः कण्टकाः इति प्रयोगः अत्र वर्तते। अतदर्थे इति किम्? अत्र पादार्थम् उदकम्। अत्र तत्र पादस्य पदिति आदेशः न भवति। अत्रापि यद्यपि यत् प्रत्ययः वर्तते तर्हि पाद्यं तत्र भवति। तत्र पादाभ्याम् उदकम् इति पादार्थम् उदकम् तत्र तदर्थे अत्र यत् प्रत्ययः वर्तते। पदभावे इके चरताबुपसंख्यानम्। अत्र पादाभ्यां चरति इति विग्रहेपि अत्र इके अर्थात् ठक् प्रत्यये परे, ठक् ठञ् इत्यादि यत्र ठस् एक इति इकः भवति। इके परे अत्र पादस्य पद आदेशः भवति। तेन पादाभ्यां चरति पदिकः। अत्र परपादिभ्यः ष्ठन् इति सूत्रेण पादशब्दात् तत्र ष्ठन् प्रत्ययः वर्तते। तेन पदिकाः पदिकी इति भवति। स्त्रीत्वविवक्षायां षिद्गौरादिभ्यः स्त्रीलिङ्गे प्रत्यये कृते सति पदिकी इति भवति। शरीरावयववचनस्य पादशब्दस्य ग्रहणम् इष्यते। यतोहि पादशब्दस्य अनेके अर्थाः वर्तन्ते। अत्र यः पादशब्दः अत्र गृह्यते तस्य कः अर्थः, कस्मिन् अर्थे अयं पादशब्दः स्वीकृतः वर्तते? उच्यते शरीरावयववाची यः पादशब्दः स एव गृह्यते। चतुर्थभाग बोधकः या केवलम् एक भाग बोधकः या पादशब्दः स न गृह्यते इत्यर्थः। शरीरावयवचनस्य पादशब्दस्य यः ग्रहणं तेन पर्णपादमाशताद् यत् इत्यनेन पदादेशः न भवति। तेन द्विपाद्यं त्रिपाद्यम् इत्यत्र तथैव स्वरूपं तिष्ठति। एवम् एतत् सूत्रस्य व्याख्यानम् अत्र जातं काशिकादृष्ट्या। अधुना विचार्यते तत्र भाष्यदृष्ट्या। भाष्यकारोऽपि केवलम् एतद् वार्तिकमेव अत्र कथितवान् यत् पदभावे चरता उपसंख्यानं, पदभावे इके चरतौ उपसंख्यानं कर्तव्यम्।
अर्थात पादेन चरति इत्यत्रापि इके अर्थात ष्ठन प्रत्यय कृते सति यह ठकारस्य इक इति आदेशे पाद इक इत्यवस्थायां पाद शब्दस्य स्थाने पद इति आदेशः भवति। अनेन सूत्रेण तेन पदिकः इति सिद्ध्यति इति वार्तिककारस्य आशयः। एतदेव व्याख्यानमपि वर्तते। अग्रे तावत् सूत्रं वर्तते वाघोषमिश्र शब्देषु। वाघोषमिश्र शब्देषु इति सूत्रविषयेपि सामान्यमेव विवेचनं वर्तते काशिकाकारस्यापि। अत्र घोषमिश्र शब्द इत्येतेषु उत्तरपदेषु सत्सु पादशब्दस्य पद इति आदेशः भवति। अत्र पदघोषः पादघोषः पन्मिश्रः पादमिश्रः पच्छब्दः पादशब्दः। अत्र पादस्य घोषः पदघोषः पादघोषः तत्र पादस्य मिश्रः या पादयोः मिश्रः इति पादमिश्रः एवं पादशब्दः पादश्चाशौ शब्दः इति पादशब्दः। अत्र पादस्य स्थाने पद आदेशः भवति घोषमिश्र शब्द इत्येतेषु उत्तरपदेषु सत्सु। तेन वैकल्पिकं विधानमेतत्। तेन पदघोषः पादघोषः पन्मिश्रः पादमिश्रः पच्छब्दः पादशब्दः इत्येवं भवति। अत्र एकं वार्तिकं वर्तते निष्के चेति वक्तव्यम्। अर्थात् निष्क शब्दे परेपि अत्र पादशब्दस्थाने विकल्पेन पद आदेशः भवति। पन्निष्कः पादनिष्कः इति प्रयोगद्वयमपि जायते। एतदेव वार्तिकं भाष्येपि उपस्थाप्य व्याख्यातम् एतत् सूत्रम्। निष्के चोपसंख्यानं कर्तव्यं पन्निष्केण पादनिष्केण। अर्थात् किमपि नूतनं व्याख्यानम् अत्र न वर्तते। केवलम् एकं वार्तिकमेव अत्र प्रस्तुतं। यस्य प्रयोगः यः प्रयोगः सूत्रेण तत्र साधितुं नार्हः इति कृत्वा एतद् वार्तिकम् अत्र उपन्यस्तम्। अग्रे तावत् वार्तिकं सूत्रं वर्तते उदकस्योदः संज्ञायाम्। उदकस्योदः संज्ञायां सूत्रविषये काशिकाकारः कथयति उदक शब्दस्य संज्ञायां विषये उद इति अयम् आदेशः भवति उत्तरपदे परे। उत्तरपदे कोऽपि शब्दः स्यात् न केवलं तत्र कश्चन विशेषः शब्दः भवति इति आग्रहः नास्ति। अतएव उदक शब्दस्य संज्ञायां विषये उद इति अयम् आदेशः भवति उत्तरपदे परतः। यथा उदमेघो नाम यस्य औदमेधिः पुत्रः। उदमेघो नाम कश्चन जनः यस्य पुत्रः औदमेघिः इति भवति। पुत्रः औदमेघिः पुत्रः। एवं उद्बाहो नाम कश्चन जनः यस्य पुत्रः औदवाही पुत्रः इति भवति। अत्र संज्ञायाः विषये वर्तते। अत्र तत्र उदमेघः इति शब्दः संज्ञां वर्तते। अत्र उदमेघः इति कश्चन पिता वर्तते यस्य उदमेघः इति नाम प्रसिद्धः वर्तते। अत्र उदमेघः इत्यत्र विषये अत्र कथम् एतत् श्रूयते। उदकानि मेहति इति उदमेघः। एवमेव अत्र उदकानि वहति इति उदवाहः। तो एवं उदकं मेहति या उदकानि मेहति इति विग्रहे अत्र घञ् प्रत्यय कृते सति उदमेघः इति भवति। एवं अत्रापि उदवाहः इत्यत्र उदकानि वहन्ति इत्यत्रापि अत्र अण् प्रत्यय कृते उदवाहः इति भवति। अत्र उदवाहः उदमेघः इति संज्ञावाचकः वाचको एतौ शब्दौ वर्तेते। अत्र उदकस्य स्थाने अत्र उद इति आदेशः उदकस्य उदः संज्ञामिति इत्यनेन जातं। तेन उदमेघः भवति उदवाहः इति भवति। यस्य अपत्यार्थे अत्र इण् तत्र अत इय इति इय प्रत्यये सति उदमेघिः औदमेघिः औदवाहिः इति भवति। संज्ञामिति किम् उदगिरिः। अत्र संज्ञा शब्दः नास्ति। अतः अत्र
उदकस्य स्थाने उद इति आदेशः न भवति। संज्ञायाम् उत्तरपदस्य उदक शब्दस्य उदादेशो भवति इति वक्तव्यम्। संज्ञायाम् अत्र उद इति आदेशः भवति, तेन अत्र एवं एतस्य स्वरूपं सिद्ध्यति। अतः उदपेशं पिनष्टि एवं क्षमतां तत्र अत्र लोहितोदः नीलोदः क्षीरोदः लोहितम लोहितम उदकम यस्मिन् सरोवरे नीलम उदकम यस्मिन् सरोवरे क्षीरम उदकम यस्मिन् सरोवरे। अत्र उदक शब्दः उत्तरपदत्वेन वर्तते, तत्र उदकस्य स्थाने उद इति आदेशः भवति। अतः तत्र एवं एतस्य उदकस्य स्थाने उद इति आदेशे सति लोहितोदः नीलोदः क्षीरोदः इत्येवं एतस्य रूपाणि भवन्ति। अधुना वयं पश्यामः भाष्यग्रन्थं, भाष्ये किं कीदृशः विचारः आगतः। संज्ञायाम् उत्तरपदस्य च इति उत्तर तथैव यथा पूर्वम् अस्माभिः उक्तम् एतदेव वार्तिकं काशिकग्रन्थे अपि व्याख्यातं वर्तते। अत्र भाष्यकारः भाष्यकारः यानि उदाहरणानि अत्र प्रास्तौ तानि एव उदाहरणानि काशिकग्रन्थेऽपि उपात्तानि सन्ति। तो संज्ञा उत्तरपदस्य चेति वक्तव्यं यहापि यथा स्यात् लोहितोदः क्षीरोदः इति एतस्य व्याख्यानम् अस्माभिः कृतमेव। अतः अत्र किमपि अधिकं न कथनीयमस्ति। अग्रे तावत् सूत्रं वर्तते एकहलादौ पूरितव्येऽन्यतरस्याम् इति सूत्रं वर्तते। एतस्यपि व्याख्यानविषये अत्र काशिकाकारः कथयति। अत्र उदकस्योदः इत्यस्य अत्र अनुवर्तनं भवति, तेन एकः असहायः। अत्र तो ही एक हलादौ पूरितव्ये अन्यतरस्याम् अत्र एक शब्दः असहायवाची वर्तते, अर्थात् तुल्य जातीयानाम् एव अनन्तरेण हलादिना हल आदिर् यस्य उत्तरपदस्य तदेक हलादि तस्मिन् एक हलादौ पूरितव्य वाचिनि अन्यतरस्याम् उदकस्य उद इति अयम् आदेशः भवति। यदा अत्र करणीयं वर्तते, अत्र एकः असहायः तुल्यजातीयानामेव अनन्तरेण हलादिना, यथा हल आदिर्यस्य उत्तरपदस्य आदि हल वर्तते, यं भूतः एक हलादि शब्दः वर्तते, तस्मिन् एक हलादौ पूरितव्य वाचिनि यत् पूरणीयं स्यात् उदकेन पूर्णः उदकेन पूर्णः कुम्भः उदकुम्भः एवं उदकेन पूर्णं पात्रम् उदकपात्रम् उदपात्रम् एवं रूपेण अत्र पूरितव्यम्। अत्र कुम्भ शब्दः वर्तते, पात्र शब्दः वर्तते, तस्मिन् परे उदकस्य स्थाने उद इति आदेशः विकल्पेन भवति। तेन उदकुम्भः उदककुम्भः पादपात्रम् उदपात्रम् उदकपात्रम् इति भवति। एक हलादौ इति किम्? उदकस्थालम्। उदकस्थालम् अत्र तथा नास्ति, पूरितव्यं तु अस्ति, किन्तु अत्र एक हलादिः नास्ति, इति हलद्वयम् अत्र जायते। एवं पूरितव्ये इति किम्? पर्वतः उदकेन न पूरितः भवति इति कृत्वा अत्रापि न भवति। यद्यपि अत्र एक हलत्वं तु वर्तते, पकारमात्रमेव हलः अत्र वर्तते, तथापि पर्वतशब्दः अत्र पूरणीयः न भवति उदकेन इति कृत्वा अत्र न भवति। एवं काशिकाकारः एतत् सूत्रस्य व्याख्यानं कृतवान्। भाष्यकारः अत्र किं कथयति तावत् विचारयामः। एक हलादौ इति किम्? उदकस्थानम्। पूर्वमेव तस्य चर्चा आगता। उच्यमानेऽपि एतस्मिन् वचने अत्र प्राप्नोति, एतदपि एक हलादिः। कथम् एक हलादिः भवति? उच्यमानेऽपि एतस्मिन् वचने अत्र प्राप्नोति, अत्र नाम उदकस्थानम् इत्यत्र प्राप्नोति। कथम्? एतदपि एक हलादि। किं कारणम्? एकैकवर्णवर्तित्वात् वाचः उच्चरित प्रध्वंसत्वाच्च वर्णानाम्। अर्थात् किं भवति? एकस्मिन् काले एकस्यैव वर्णस्य उच्चारणं सम्भवम्। तत्र वर्णद्वयस्य एककालेन उच्चारणं सम्भवं नास्ति। एकैकवर्णवर्तित्वात् वाचः, वाण्याः एकैकवर्णवर्तित्वं वर्तते। कथम्? उच्चरित प्रध्वंसत्वाच्च। तत्र उच्चर्यते, तिष्ठति, नश्यति।
अर्थात ज्ञानेच्छा प्रयत्नानां क्षणद्वयावस्थातित्वं तत्र प्रथमः क्षणः उत्पत्तिक्षणः, द्वितीयः क्षणः स्त्रीक्षणः, तृतीय क्षणे नश्यति। तो मुख्यतया एक क्षणावस्थायी एव उच्यते। अतः वर्णोच्चारणमपि क्रियारूपं फलतः तस्यापि अत्र तथैव स्थितिः वर्तते। एकैकवर्णवर्तनी वाक् न द्वौ युगपत् उच्चारयति। अतः अत्र एक वर्णवत्ता सकारेपि आगता, एक वर्णवत्ता थकारे वर्णद्वयत्वं कथम् आगतम्? तद्यथा गौरित्युक्ते यावत् गकारे वाक् प्रवर्तते न तावत् औकारे न तावत् विसर्जनीये, यावत् गौकारे यावत् औकारे न तावत् गकारे न विसर्जनीये, यावत् विसर्जनीये न तावत् गकारे नापि औकारे। उच्चरित प्रध्वंसितत्वाद् वर्णानाम् उच्चरितः वर्णः प्रध्वस्तः इति नियमः वर्तते। तर्हि एक हलादित्वं तु भवत्येव। तदा उच्यते अथ अपरः प्रयुज्यते न वर्णः वर्णान्तरस्य सहायकः। कश्चन वर्णः वर्णान्तरस्य सहायः न भवति इत्यर्थः। अत्र एकैकवर्णवृत्तित्वाद् वाचः इति यत् कथनं वर्तते भाष्यकारस्य, तद्विषये कैयटः किञ्चित् चिन्तयति। यदि अनेकवर्णस्य युगपत् उच्चारणं स्यात् तदा स्थानशब्दः एकहलादिः न स्यात्। क्रमोच्चरिता अपि वर्णाः यद्यवतिष्ठेरन् घटादिवत् तदा स्थानशब्दे युगपद्वयोरुपलम्भः आदित्वं स्यात् यतश्चोच्चारणे नाप्युपलब्धौ वर्णानां यौपद्यम्। अर्थात एकस्मिन् क्षणे एकस्य वर्णस्य उच्चारणं संभवं, वर्णद्वयस्य युगपदुच्चारणम् असंभवम् इत्यर्थः। अतः अत्र एकवर्णत्वं तु भवत्येव स्वयमेव स्थानमित्यत्र। तस्मात् एकस्यैव हल आदिः इति आदित्वम् इति नार्थः एकग्रहणेन हलादौ इत्येव आजादिनिवृत्त्यर्थं वक्तव्यं। केवलं हलादौ इत्येतत् एक शब्दस्य आवश्यकता नास्ति। एवं तर्हि एक हलादि इत्युच्यते सर्वश्च एक हलादि ततः प्रकर्ष विज्ञायते साधीयो यः एक हलादि। एवं तस्य अर्थः भवति। कश्च साधीयः? यत्र एकं हलम् उच्चार्य अच उच्यते तदैव एक हलादि कथ्यते। एवं रूपेण एतस्य सम्यक् व्याख्यानम् अत्र विहितं वर्तते। अद्यैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।